दशकं 92 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीहरये नमः। वेदै सर्वाणि कर्माणि यफलपरतया वर्णितानीति बुद्ध्वा ताने त्वय्यर्पितान्ये वहि समनुचरन् यानि नैष्कर्म्यमीश मा भूद्वेधैर्निषद्धे कुहचिदमन कर्मवाचां प्रवृत्ति दुर्भजं चेदवाप्तं तदपि खलु भवत् यर्पये चित्प्रकाशे यस्त्वन्यकर्मयोगस्तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां स्वत्वैकरूपां दृशति हृदि मृधि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैरपि च विरचितैः शक्तितो भक्तिभूतैर्नित्यं वर्यां सपर्यां विदधहि विभो त्वत्प्रसादं भजेयम्। स्त्रीशूद्रास्त्वत्कथादि श्रवणविरहिता आसतां तेदहार्हात् त्वत्पादासन्नयाथान् द्विजकुलजनुषो हन्तशोचाम्यशान्तान् वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तो दृप्ता विद्यापि जात्यै किमु न विदधते तादृशं मा कृता माम्। पापोऽयं कृष्णरामेत् यभिलपति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनी यानि मे विघ्नितानि भ्राता मे वन्द्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्युच्चैरसन्ति त्वयि निहितमतिं दादृशं मा कृता माम्। श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभेस्त्रेतायां सृक्सृवाद्यं कितमरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैर्विलसदरिगतं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यै रिहकलिसमये मानुषा स्वां भजन्ते। सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैर्निर्यत्नैरेव मार्गैर्किल धनचिरात् त्वत्प्रसादं भजन्ते जातास्त्रेता कृतादौ अपि हि किल कलौ सम्भवं कामयन्ते दैवा तत्रैव जातान् विषयविषरसैर्मा विभो वञ्चयास्मान्। भक्तास्तावत् कलौ स्युर्धरमिलभुवि ततो भूरिशस्तत्र चोचैः कावेरीं ताम्रपर्णीम् अनुकिलकृतमाल् अञ्च पुण्यां प्रतीचीं हामामप्येदधन्तर्भवमपि च विभो किञ्चिदञ्चद्रसं त्वय्याशा पाशैर्निबध्य भ्रमयन भगवन् पूरयध्वन्निषेवाम्। दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित्
परीक्षित् हन्तुं व्याकृष्टखड्गो पिनविनिहतवान् सारवेधी गुणांशात् त्वत्सेवाद्याशु सिद्ध्ये असदिह न तथा त्वत्परे चैषभीरुर्यत्तु प्रागेव रोगा दिभिरपहरते तत्र शिक्षयैनम् गङ्गा गीता च गायत् यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामादिपूजा परपुरुष तथैगादशी नामवर्णाः एतान्यष्टाप्ययन्तान् ययि कलिसमये त्वत्प्रसादप्रवृद्धया क्षिप्रं मुक्तिप्रदानी त्ययि पिदधुर्ऋषयः तेषु मां सज्जयेताः देवर्षीणां पितॄणाम् अपि न पुनरुनि किङ्करो वासभूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्म यकिलमपनुतः एव चित्तस्थितस्त्वं तन्मे पापोततापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।